द्रुपदो द्रौपदेयाच सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खां दद्महो पृथक् पृथक् नघोषो धृतराष्ट्राणां हृदयानि व्यधारयेत् नभश्च पृथिवीं चैव प्रमदो व्यनुनादयन् अधव्यवस्थितां दृष्ट्वा धृतराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुर्यज्ञमपाण्डवः ऋषिकेशां तदा वाक्यविदः माहमहीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेत्य च यावदेतान्निरीक्षाहं योद्धुतमानवस्थिताम् कैर्मयो सह योद्धव्यमस्मिन् रणसमुद्यमे योत्समनानवेक्ष्येऽहं ये तत्र समागता धृतराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये सभयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीर्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्यतान् पार्थान् पितॄनदपितामहम् आचार्यन् मधुरान् भ्रातॄन् पुत्रौ सुतौ सखीं सदा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य न कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विष्णो विषीदन्त्यधमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युक्तं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपदुच्च शरीरे मे रोमहर्षाश्च जायते गाण्डीवं संस्कृते हस्ता शक्त्यैव परिदह्यते न च शक्नोम्यवस्थातुं रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगे जीवितेन वा येषा भक्ते काङ्क्षितं नो राज्यं भोगा सुखानि च तयमेव युद्धे प्राणं सक्ता धनानि च आचार्यः पितरः पुत्रास्तदैव च पितामहः मातॄणां ससुरान् पौत्रान् श्यालाः सम्बन्धिनिस्तथा एतान्न हन्तुमिच्छामि गतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य यतो किं नु मही कृते निहत्य धृतराष्ट्रान्नः कः प्रीतस्य जनार्दन पापमेवाश्रयेदस्मान् अथ
त्वयितां न ततायिनीम् तस्मान्नार्हवयं हन्तुं दद्राष्ट्रान् बान्धवान् स्वजनं हि कलं हत्वा सुखिनं स्वाममाधव यज्ञव्यजेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृष्ण मधर्मोऽपि भवत्युत अधर्माभिविवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः